అన్నయ్య గారు ఎంఎం ప్రసాద్ గారు పంపించిన శ్రీహరి స్తోత్రాన్ని ఆలపిస్తున్నాను బంధుమిత్రులందరికీ నమస్కరిస్తూ జగజ్జాలపాలం కనత్కంఠమాలం శరచంద్రపాలం మహాదైత్యకాలం నభో నీలకాయం దురావారమాయం సుపద్మా సహాయం భజేహం భజేహం సదాంభో దివాసం गलत्पुष्पहासं जगत्पन्निवासं शतादिच्यपासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसत् भजेहं भजेहं. भजेऽहं रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारम् चिदानन्दरूपम् मनोग्नस्वरूपं धृतानेकरूपं भजेहं भजेहं जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेहं भजेहम् कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्थशूलं भजेहं भजेहं समस्तामरेशं भिरेफाफकेशं जगद्बिम्बलेशं हृदाकाशवेशम् सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेऽहं भजेहं भजेहं सुरालीबलिष्ठं त्रिलोकी वरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम्भोधितीरं भजेहं भजेऽहम् रमावामभागं तलालग्ननागं कृताधीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैस्सम्परीतं गुणाघैरतीतं भजेहं। भजेहं फलश्रुति इदं यस्तु नित्यं समाधाय चित्तं फटे दष्टकं कण्ठहारं मुरारे सविष्णोर्विशोकं ध्रुवं याति लोकं जराजन्मशोकं पुनर्विदन्ते नो इति श्रीपरमहंसस्वामी ब्रह्मानन्दविरचिता श्रीहरिस्तोत्रम्